सर्वे छात्राः ध्यानेन शृण्वन्तु। अहं सर्वान् छात्रान् प्रश्नं पृच्छामि। सर्वे छात्राः हस्तस्थापनं करिष्यन्ति। अवगतम्? आम् श्रीमन्। प्रथमः प्रश्नः, वयं स्वकीयं चित्रं क्लिक् इति कृत्वा केन यन्त्रेण सम्पादयामः? प्रश्नः पुनः शृणोतु। वयं क्लिक् इति कृत्वा स्वचित्रं केन यन्त्रेण सम्पादयामः? भवती वदतु। मोबाइलेन। अति उचितं, शोभनं। पृच्छतु। मोबाइलस्य संस्कृतं किं? वदतु। चलदूरभाषयन्त्रेण। अति शोभनं। पृच्छतु। द्वितीयः प्रश्नः, ध्यानेन शृण्वन्तु। मोबाइल इति यन्त्रेण वयम् अन्यानि कानि कार्याणि कुर्मः? किं प्रेषयामः, किं च शृणुमः? भवान् वदतु। सन्देशं, गीतानि च शृणुमः। शोभनं। पृच्छतु। अति उचितं। मोबाइल यन्त्रेण चलदूरभाषयन्त्रेण वा वयम् अन्यानि कानि कार्याणि कुर्मः? गीतानि शृणुमः, सन्देशं प्रेषयामः। उचितं। तृतीयः प्रश्नः, ध्यानेन शृण्वन्तु। डिजिभारतं करणाय, डिजिटल इंडिया इत्यस्य विषये श्रूयते सर्वे। डिजिटल इंडिया डिजिभारतं करणाय एतादृशानां यन्त्राणाम् अन्यानि कानि विशिष्टानि कार्याणि सन्ति? अस्तु छात्राः, अद्य वयं डिजिभारतं, डिजिटल इंडिया डिजिभारतम् इति पाठस्य माध्यमेन एभिः यन्त्रैः कानि कार्याणि कुर्वन्ति वयम् इति पठिष्यामः। प्रकरणमस्ति डिजिभारतम्। सर्वे छात्राः स्वकीयानि पुस्तकानि उद्घाटयन्तु। पश्यन्तु। उद्घाटितानि? पश्यन्तु सर्वे छात्राः, ध्यानेन पश्यन्तु। अद्य सम्पूर्णविश्वे डिजिटल इंडिया इत्यस्य चर्चा श्रूयते। अस्य पदस्य कः भावः इति मनसि जिज्ञासा उत्पद्यते। कालपरिवर्तनेन सह मानवस्य आवश्यकता अपि परिवर्तते। प्राचीनकाले ज्ञानस्य आदानप्रदानं मौखिकमासीत्। अवगतम्? आम् श्रीमन्। विद्या च श्रुतिपरम्परया गृह्यते स्म। अनन्तरं तालपत्रोपरि, भोजपत्रोपरि च लेखनकार्यम् आरब्धम्। परिवर्तिनीकाले कर्गदस्य, लेखिन्याः च आविष्कारेण सर्वेषामेव मनोगतानां भावानां कर्गदोपरि लेखनं प्रारब्धम्। टङ्कणयन्त्रस्य आविष्कारेण तु लिखिता सामग्री टङ्किता सती बहुकालाय सुरक्षिता तिष्ठति। इदं टङ्कणयन्त्रं पश्यन्तु सर्वे छात्राः। इदं टङ्कणयन्त्रम्, अस्य सहायतया लिखिता सामग्री सुरक्षिता अस्ति। अवगतम्? आम् श्रीमन्। वैज्ञानिक प्रविधेः, पश्यन्तु पुस्तकेषु, वैज्ञानिक प्रविधेः प्रगति यात्रा पुनरपि अग्रे गता। अद्य सर्वाणि कार्याणि संगणक नामकेन यन्त्रेण साधितानि भवन्ति। संगणक नामकं यन्त्रं जानन्ति भवन्तः वा? जानन्ति? इदं संगणकयन्त्रम्, इदं कीबोर्ड, कुञ्जीपटलं। संगणकयन्त्रमाध्यमेन पश्यन्तु। जानन्ति न वा? आम् श्रीमन्। इदं संगणकयन्त्रं। संगणकयन्त्रमाध्यमेन अद्य सर्वाणि कार्याणि साधितानि भवन्ति। समाचारपत्राणि, पुस्तकानि च कंप्यूटर माध्यमेन पठ्यन्ते, लिख्यन्ते च। कर्गदोद्योगे वृक्षाणामुपयोगेन वृक्षाः कर्तन्ते स्म। परं संगणकस्य अधिकाधिकप्रयोगेण वृक्षाणां कर्तने न्यूनता भविष्यति इति विश्वासः। अनेन पर्यावरणस्य सुरक्षायाः दिशि
महान् उपकारो भविष्यति। अवगतम्? आम् श्रीमान्। अग्रे पश्यन्तु अग्रिमपृष्ठे। अधुना आपणे वस्तुक्रयार्थं रूप्यकाणाम् अनिवार्यता नास्ति। क्रेडिट् कार्ड्, डेबिट् कार्ड् इत्यादयः सर्वत्र रूप्यकाणां स्थानं गृहीतवन्तः। वित्तकोशस्य बैंकस्य चापि सर्वाणि कार्याणि सङ्गणकयन्त्रेण सम्पाद्यन्ते। बहुविधाः अनुप्रयोगाः ऐपः मुद्राहीनाय विनिमयाय सहायकाः भवन्ति। कुत्रापि यात्रा करणीया भवेत् रेल यात्रापत्रस्य वायुयान यात्रापत्रस्य अनिवार्यता अद्य नास्ति। सर्वाणि पत्राणि अस्माकं चरदूरभाषयन्त्रे ईमेल जानन्ति? नहीं। ईमेल इति स्थाने सुरक्षितानि भवन्ति। यानि सन्दर्श्य वयं सौकर्येण यात्रायाः अनन्तरं गृह्णीमः। चिकित्सालये अपि उपचारार्थं रूप्यकाणाम् आवश्यकताद्य न अनुभूयते। सर्वत्र कार्ड् माध्यमेन ई-बैंक माध्यमेन शुल्कं प्रदातुं शक्यते। तद्दिनं नातिदूरं यदा वयं हस्ते एकमात्रं चलदूरभाषयन्त्रमादाय सर्वाणि कार्याणि साधयितुं समर्थाः भविष्यामः। चलदूरभाषयन्त्रम् इदमस्ति, पश्यन्तु। अस्य माध्यमेन अद्य वयं सर्वाणि कार्याणि साधयितुं समर्थाः भवामः। अग्रे पश्यन्तु। वस्त्रपुटके रूप्यकाणाम् आवश्यकता नास्ति, न भविष्यति। वस्त्रपुटके जेब में वस्त्रपुटके रूप्यकाणाम् आवश्यकता अद्य नास्ति। पासबुक, चेकबुक इत्यनयोः आवश्यकता न भविष्यति। पठनार्थं पुस्तकानां समाचारपत्राणाम् अनिवार्यता समाप्तप्राया भविष्यति। लेखनार्थं अभ्यासपुस्तिकायाः, कर्गदस्य वा नूतनज्ञानान्वेषणार्थं शब्दकोशस्यापि आवश्यकता न भविष्यति। अपरिचितमार्गस्य ज्ञानार्थं मार्गदर्शकस्य मानचित्रस्य आवश्यकतायाः अनुभूतिः अपि न भविष्यति। एतत् सर्वम् एकेनैव यन्त्रेण कर्तुं शक्यते। एकेनैव यन्त्रेण, मोबैलेन एकेनैव यन्त्रेण कर्तुं शक्यन्ते। शाकादिक्रयार्थं, फलक्रयार्थं, विश्रामगृहेषु कक्षं सुनिश्चितं कर्तुं, चिकित्सालये शुल्कं प्रदातुं, विद्यालये महाविद्यालये चापि शुल्कं प्रदातुं, किं बहुना दानमपि दातुं चलदूरभाषयन्त्रमेव अलम्। इदं चलदूरभाषयन्त्रं पर्याप्तमस्ति। डिजिभारतम् इति अस्यां दिशि वयं भारतीयाः उत्गत्या अग्रे सरामः। अवगतम्? आम् श्रीमान्। अधुना अनुवाचनं करिष्यन्ति। भवान् उत्तिष्ठ अनुवाचनं कुरु। अस्य पाठस्य अद्य सम्पूर्णं उच्चैस्वरेण तस्य चर्चा श्रूयते। अस्य पदस्य कः भावः इति मनसि जिज्ञासा उत्पद्यते। कालपरिवर्तनेन सह मानवस्य आवश्यकता अपि परिवर्तते। प्राचीनकाले ज्ञानस्य आदानप्रदानं मौलिकम् आसीत्। विद्या च श्रुतिपरम्परायां गृह्यते स्म। अनन्तरं कालपत्रोपरि, भोजपत्रोपरि च लेखनं कार्यम् आरब्धम्। परिवर्तने काले कर्गदस्य लेखनायोः च आविष्कारेण सर्वेषामेव मनोगतानां भावानां कर्गदोपरि लेखनं प्रारब्धम्। अलम्। भवान् शब्दः उच्चारितः विधीयते। पूर्वम् अशुद्धम् उच्यते। परिवर्तने पुनः वदतु। परिवर्तने कः शुद्धम् उच्चारिष्यति? अस्य उच्चारणं कः करिष्यति छात्रः? हस्तस्थापनं करिष्यन्ति? हस्तस्थापनं कुरु। कः शुद्धम् उच्चारयिष्यति? भवती? नहीं। नहीं। भवान्? नहीं। परिवर्तिनी। अधुना शुद्धम् उचितं। पश्यतु, वदतु। तिनि, परिवर्तिनी।
नहीं, परिवर्तिनी, तिनी की परिवर्तिनी शोभनम, शोभनम परिवर्तिनी। अग्रे अग्रे प्लीज भवती पठतु। उच्च स्वरेण अतिष्ठत्, शोभनम तिष्ठतु, तिष्ठतु। अग्रे हर्ष भवान् पठतु। अधुना आत्मवस्तु कार्याणि उत्पन्नानाम् अनिवार्यं नास्ति। डेबिट् कार्ड्, क्रेडिट् कार्ड् इत्यादीनां सर्वत्र उत्पन्नानां स्थानं विद्यन्ते। वित्तकोशस्य ब्याङ्कस्य चापि सर्वाणि कार्याणि सङ्गणकयन्त्रेण सम्पाद्यन्ते। बहुविधाः अनुप्रयोगाः मुद्राहीनाय विनिमयाय सहायकाः सन्ति। अलम् शोभनम्। अग्रे अग्रे भवती पठतु। अवगतम्? आम् श्रीमान्। अधुना सर्वे छात्राः पश्यन्तु अत्र। ये शब्दाः कठिनाः अत्र पाठे सन्ति तान् पश्यन्तु। चित्रमाध्यमेन पाठमाध्यमेन मौनं धारयन्तु। अत्र पश्यन्तु सर्वे छात्राः। शब्दः आगतः पाठे श्रुति परंपरया। अत्र पश्यन्तु श्रुति परंपरया। अस्य अर्थः पहले से सुना जाता हुआ। श्रुति परंपरा का अर्थ होता है कि जो बात पहले से सुनी जाती रही। अब जैसे पहले मौखिक ज्ञान था, आपने पढ़ा पुस्तक में, पाठ में पढ़ा, पूर्वम आदान प्रदान ज्ञानस्य आदान प्रदानम केवलम मौखिकमासीत्। मौखिक रूप से ज्ञान दिया जाता है। श्रुति परंपरा से ये सुना जाता है। अत्र समासः समासविधिना अवगच्छन्तु सर्वे। अत्र विग्रहः अस्ति श्रुतेः परंपरया। कः समासः अत्र? षष्ठी तत्पुरुषः। षष्ठी तत्पुरुषः कथं? यत् कारकाणि सन्ति, कारक पढ़े आपने। कर्ता ने कर्म को करण से के द्वारा संप्रदान के लिए अपदान से संबंध का एक अधिकरण देकर संबंध। अत्र संबंध कारकः अस्ति। संबंध कारके षष्ठी विभक्ति भवति। अवगतम्? अतः तत्पुरुष समासः, षष्ठी तत्पुरुष समासः। अग्रे कर्तृत्वोद्योगः इति शब्दः आगतः। कर्तृत्वोद्योगः कस्य अर्थः? कागज का उद्योग, कागज बनाने का कारखाना, फैक्ट्री। अवगतम्? आम् श्रीमान्। अत्र संधि अस्ति कर्गद जमा उद्योगः। कर्गदस्य अन्तिम अक्षरः कः अस्ति? अन्तिम अक्षरः कः अस्ति? कर्गदस्य अ जमा उ इति मिलित्वा ओ गुण संधि अत्र जाता। अवगतम्? आम् श्रीमान्। का संधि जाता? गुण संधि जाता।
अवगतम्? अग्रे पश्यन्तु वित्तकोशस्य अस्य अर्थः बैंक के वित्तकोश बोलते हैं बैंक, ठीक है। खजाना भी कहते हैं, निधि भी कहते हैं, कह सकते हैं उसको। और अस्य पद परिचय वित्तकोश शब्द षष्ठी विभक्ति एक वचन। अग्रे डेबिट कार्ड जानन्ति सर्वे? पश्यन्तु डेबिट कार्ड इदमस्ति। अस्य माध्यमेन वयं मुद्रा विनिमयं कर्तुं शक्नुमः न वा? डेबिट कार्ड पैसे निकलवाने का कार्ड या पत्र, एटीएम कार्ड भी कह सकते हैं इसको। तो ये आपने देखा। अनुप्रयोग, विभिन्न प्रकार के अनुप्रयोग, आप उनके नाम जानते हैं। अनुप्रयोग ऐप, मोबाइल में आप देखते हैं ऐप, विभिन्न प्रकार के ऐप हैं। जैसे मोबाइल में किसी प्रकार का ऐप देख सकते हैं आप। व्हाट्सएप, विभिन्न ऐप सन्ति मोबाइले। अवगतम्? अग्रे सौकर्येण पश्यन्तु शब्दः सौकर्येण। सौकर्येण शब्द का अर्थ होता है आसानी से। जैसे हम रेल यात्रा आसानी से कर सकते हैं, हमें किसी कार्ड की जरूरत नहीं, घंटा पाठ करेगा। अग्रे सौकर्य शब्दं अतो शब्दः सौकर्यः अस्ति, तृतीया विभक्ति अस्ति, एकवचनम् अस्ति। अवगतम्? अधुना अहं सर्वान् प्रश्नान् पृच्छामि, भवन्तः उत्तरं दास्यन्तु। अवगतम्? ध्यानेन शृण्वन्तु। प्रश्नः प्रथमः। प्राचीनकाले, ध्यानेन शृण्वन्तु, प्राचीनकाले ज्ञानस्य आदानप्रदानं कथमासीत्? प्राचीनकाले ज्ञानस्य आदानप्रदानं कथमासीत्? भवान् वदतु। मौखिकम्, अत्युचितं, श्रवणं तिष्ठतु। अग्रिमः प्रश्नः ध्यानेन शृणोतु। भवान् ध्यानेन पश्यतु, शृणोतु। अद्य गणना आदीनि सर्वाणि कार्याणि केन यन्त्रेण भवन्ति? गणना आदि कार्याणि केन यन्त्रेण भवन्ति? भवान् वदतु। संगणक यन्त्रेण, अत्युचितं, श्रवणं तिष्ठतु। संगणक यन्त्रेण अद्य गणना आदीनि इंटरनेट माध्यमेन सर्वाणि कार्याणि भवन्ति। बहु शोभनम्। अग्रिमः प्रश्नः ध्यानेन शृण्वन्तु। कस्मिन् उद्योगे, ध्यानेन, कस्मिन् उद्योगे वृक्षाणां कर्तनं भवति? कस्मिन् उद्योगे वृक्षाणां कर्तनं भवति? भवान् वदतु। नहीं। कस्मिन् उद्योगे? भवान् उच्चस्वरेण पूर्णरूपेण उत्तरं भवति। वदतु। कर्गद उद्योगेन, कस्य उद्योगेन? कर्गद उद्योगे वृक्षाणां कर्तनं भवति। कस्मिन् उद्योगे? कर्गद उद्योगे। कस्मिन् उद्योगे? कर्गद उद्योगे। तिष्ठन्तु, शोभनम्। कर्गद उद्योगे वृक्षाणां कर्तनं भवति। वृक्षा कर्तन्ते कर्गदस्य कृते। यदि कर्गदस्य प्रयोगं वयं कुर्मः तर्हि किं स्यात्? वृक्षाणां कर्तनं स्यात्। वृक्षस्य हानिः जायते, वृक्षाणां हानिः यदि जायते तर्हि पर्यावरणस्य हानिः जायते। अवगतम्? अधुना अहं पुनः कथयामि विधिभारतं किम् अस्ति इति विषये। पश्यन्तु सर्वे छात्राः, चार्टस्य माध्यमेन, चित्राणां माध्यमेन अहं बोधयामि। ध्यानेन पश्यन्तु। सर्वप्रथमं छात्राः, सर्वप्रथमं प्राचीनकाले शिक्षायाः आदानप्रदानस्य केन रूपेण भवति स्म? मौखिकं भवति स्म। पश्यन्तु, अत्र गुरुः तिष्ठति, नीचे छात्राः तिष्ठन्ति। गुरुकुले, प्राचीनकाले गुरुकुले
ज्ञानस्य आदानप्रदानं भवन्ति स्म। अवगतम्? ज्ञानं केवलं मौखिकम् आसीत्। तदनन्तरं ताडपत्रोपरि ताडपत्राणि सन्ति। पश्यन्तु, ताडपत्रोपि लेखनकार्यम् आरब्धम्। तदनन्तरं पश्यन्तु ताडपत्राणि, अत्र पश्यन्तु, ताडपत्रे लिखिताः सन्ति न वा? ताडपत्रे लेखनकार्यम् आरब्धम्। तत्पश्चात् भोजपत्रे, यत्र वयं भोजनं कुर्मः, पत्तल भी आप कहते हैं गाँव में, पत्तल पर खाते हैं ना भोजन, उन पर पहले लिखा जाता है भोजपत्रे। भोजपत्रे अपि ताडपत्रे, भोजपत्रे, तदनन्तरं ताम्रपत्रे लेखनम् आरब्धम्। अवगतम्? तदनन्तरं आवश्यकताविष्कारस्य जननी अस्ति। तदनन्तरम् आविष्कारः जातः टङ्कणयन्त्रस्य। कस्य आविष्कारः जातः? टङ्कणयन्त्रात् पूर्वं लेखन्याः आविष्कारः जातः, गर्गदस्य आविष्कारः जातः, लेखन्याः आविष्कारः जातः, गर्गदस्य आविष्कारः जातः। अवगतम्? परन्तु गर्गद उद्योगस्य कृते वृक्षाणां हानिः जायते, अतः टङ्कणयन्त्रस्य आविष्कारः जातः। अवगतम्? पश्यतु, इदं टङ्कणयन्त्रम्। टङ्कणयन्त्रस्य आविष्कारः जातः। अस्याः समस्याः समाधानाय यथा वृक्षाणां कर्तनं न भवेत्, अस्याः समस्याः समाधानाय अन्य यन्त्रस्यापि आविष्कारः जातः। तत् यन्त्रं सङ्गणकयन्त्रम्। पश्यन्तु, कर्गद उद्योगः स्थापितः। कर्गद उद्योगे वृक्षाणां कर्तनं भवन्ति स्म। तदनन्तरं कम्प्यूटरस्य आविष्कारः जातः, सङ्गणकयन्त्रस्य आविष्कारः जातः। पश्यन्तु, इदं सङ्गणकयन्त्रम्। अनेन वयम् अद्य सर्वाणि कार्याणि कर्तुं शक्नुमः। अवगतम्? कंप्यूटर माध्यमेन वयं समाचारपत्राणि पठिष्यामः, पठामः। अन्ये समाचारपत्राणि पठामः, पुस्तकानि पठामः, किमपि पठामः। गूगल इत्यत्र लिखित्वा अद्य वयं किमपि पठामः। एवं न वा? अवगतम्? अद्य सर्वाणि कार्याणि, यदा वयं बैंके गमिष्यामः, बैंक समझते न, बैंक वित्तकोशे, इदं वित्तकोशम्। वित्तकोशे वयं यदि गमिष्यामः तर्हि सर्वाणि कार्याणि वित्तकोशे भविष्यन्ति। वित्तकोशे भवन्ति न वा? अद्य इतः अपि आविष्कारः जातः। वयं यदि आपणे गमिष्यामः, बाजार में यदि हम जाते हैं, आपणे यदि वयं गमिष्यामः तर्हि अस्माकं वस्त्रस्यूते रूप्यकाणाम् आवश्यकता नास्ति। अद्य वयं क्रेडिट कार्ड इति माध्यमेन मुद्राविनिमयं कर्तुं शक्नुमः। अनेकान् वस्तून् क्रीणामः वयम्। अवगतम्? अद्य स्यूतपुटके, वस्त्रपुटके रूप्यकाणाम् आवश्यकता नास्ति। इति डिजिटल इंडिया, इत्येव डिजिटल भारतम्। अवगतम्? अद्य अन्यापि यदि वयम् आपणे गमिष्यामः तर्हि इति यन्त्रं पश्यन्तु सर्वे। इति यन्त्रमस्ति स्वाइप यन्त्रम्। स्वाइप यन्त्रम्। यदि मत्पार्श्वे, यदि कस्यापि पार्श्वे धनं नास्ति, एटीएम अस्ति, तर्हि अत्र स्वाइप यन्त्रे संघर्षणं कृत्वा, इत्यस्य संघर्षणं कृत्वा वयं मुद्राविनिमयं करिष्यामः। अवगतम्? भवन्तः पश्यन्तु, मोबाइलं चलदूरभाषं, अत्र वयं व्हाट्सएप माध्यमेन सन्देशं प्रेषयामः, किमपि चित्रं सम्पादयामः, चित्रं प्रेषयामः, स्वकीयं चलचित्रमपि प्रेषयामः व्हाट्सएप माध्यमेन। अत्र फेसबुक पश्यन्तु, सर्वे जानन्ति फेसबुक विषये। वयं यदि फेसबुक चलामः, फेसबुक माध्यमेन अपि विचाराणाम् आदानप्रदानं कर्तुं शक्नुमः।
ईमेल अत्र ध्यानेन पश्यन्तु ईमेल इत्यत्र अस्माकं सर्वाः सूचनाः सुरक्षिताः सन्ति। वयम् अद्य ईमेल इत्यत्र अस्माकं मोबाइले व्यक्तिगत समूह ईमेल इत्यत्र वयं सर्वान् सूचनान् एकत्रीकर्तुं शक्नुमः। अद्य मुद्राविनिमयाय यदि वयं किमपि वस्तु क्रेतुम् इच्छामः तर्हि पेटीएम इति माध्यमेन, अमेज़न इति माध्यमेन, भीम ऐप इति माध्यमेन मुद्राविनिमयं कर्तुं शक्नुमः। अद्य एकः अपि आविष्कारः जातः बारकोड। यदि वयं मोबाइलेन बारकोड इति चित्रं सम्पादयित्वा वस्तुस्थाने रूप्यकाणां विनिमयं कर्तुं शक्नुमः इति एव डिजिभारतम्। अवगतम्? यदि वयं डिजिभारतस्य एतादृशानां यन्त्राणां माध्यमेन प्रयोगं करिष्यामः तर्हि वयं डिजिभारतं करणाय, भारतस्य डिजिभारतं करणाय अवश्यमेव समर्थाः भविष्यामः। तदा वयं विकासपथे अग्रेसराः भवामः। अवगतम्? अस्तु, अधुना अहं पाठम् अवगतं न? उचितरूपेण अधुना अहं प्रश्नान् पृच्छामि। ध्यानेन शृण्वन्तु। ध्यानेन सर्वप्रथमं कुत्र लेखनं प्रारब्धम्? अत्युचितं, शोभनं, तिष्ठतु। आपणे वस्तुक्रयार्थम् अद्य वयं रूप्यकाणां स्थाने कस्य प्रयोगं कर्तुं शक्नुमः? डेबिट कार्डस्य, क्रेडिट कार्डस्य च। शोभनम्, अत्युचितं, तिष्ठतु। विभिन्नानां ऐपानां नामानि वदतु। विभिन्नानां ऐपानां वदतु। गूगल ऐप, पे ऐप, पेटीएम ऐप, अमेज़न ऐप। अतिशोभनं, तिष्ठतु, बहु उत्तमम्। अधुना सर्वे छात्राः गृहकार्यं लिखन्तु। गृहकार्यं लिखन्तु। डिजिभारतं करणाय डिजिभारतम् अस्मिन् पाठे भिन्न ऐपानां नामानि लिखित्वा तेषां कार्याणि अपि लिखित्वा आनयन्तु। सभी छात्र डिजिभारतम् इस पाठ में प्रयोग किए गए विभिन्न प्रकार के जो ऐप हैं उनके नाम लिखकर और उनके कार्यों को लिखकर सबने लिखकर डाला अपनी अपनी कागजों। अवगतम? शुभमस्तु।